नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। एभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम्। ॐ अपैतु मृत्युरमृतन्न आगनु वैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेर्वाभिनः शीयतागुं रयिः सतदा नश्यतीपतिः। ॐ परं मृत्यो निपरेः पन्थायस्ते स्व इतरो देवयानातु। चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजागुं रीरिषो मोत वीरान्। ॐ वातं प्राणं मनसान्वारभामहे प्रजापतियो भुवनस्य गोपाः। स नो मृत्योस्त्रायतां वाक्त्वगंहसो ज्योग्जीवा जरामशीमहि। भूयादधयद्यमस्य बृहस्पते अभिषस्तैरमुञ्चः प्रत्यूहतामश्विना मृत्युमस्माद्देवानामग्नेभिषदाशतेभिः। ॐ शल्कैरग्निमिन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोरुरुध्वाति मृत्युन्तराम्यहम्। हरिगुं हरन्तमनुयन्तु देवा विश्वस्येशानं वृषभं मतीनाम्। ब्रह्मस्वरूपमनुमेदमागादयनं मा व्यवधेन् विक्रमस्व। ॐ माशितो मृत्यो मा वधेन् मा मे बलं विवृहो मा प्रमोषीः। प्रजां मा मे रीरिष आयुरुग्रचक्षुसन्त्वा हविषा विधेम। ॐ मानो महान्तमुतमानो अर्भकं मानो उक्षन्तमुतमान उक्षितं मानोपधेः पितरं मोदमातरं प्रियामाणस्तनवो रुद्ररीरिषः। ॐ मानस्तोके तनये मान आयुषि मानो कोशमानो अश्वेषु वीरान् मानो रुद्रभामितो विधीर्हविष्मन्तो नमसा विधेमते। ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव। यत्कामास्य जुहमस्तन्नो अस्तु वयज्ञस्यामपतयोरयीणाम्। ॐ यत इन्द्रभयामहे ततो नो अभयं कृधि मघवन् जग्धतपतन्न ओतये विद्वैषवमृतोतिः। ॐ सुस्थिता विषस्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुर एतनस्तु स्थिता अभयङ्करः। ॐ त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ अपमृत्युमपक्षुधमपेतशपथं जहि अथा नो अग्न आवह रायस्पोषकं सहस्रणम्। ॐ एते सहस्रमयुतं पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे। ॐ मृत्यवे स्वाहा। ॐ मृत्यवे स्वाहा।